ओम श्रीमन महागणाधिपतये नमः। वहाँ से फूल तोड़ के लाया। बोल। श्री कृष्ण नमः। और लाओ। ओम सुमुखस्यैव दन्तस्य कपिलो कद्वागा लम्बोदरो विनायका धूमकेतुर्घातयो बालबन्धो गजानाथो देवाय च प्रवेशे मंगल मांगे शिवे सर्वास्ताके शरणे त्र्यंबके गौरी नारायणी नमस्ते सर्वदा सर्वार्थसाधिके विजेते भगवान देव लगनं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मी क्रियादिक्रम लाभं तेषां तेषां कृतस्तेषां राजा एतां यत्र योगेश्वर अस्मते सकल कल्याणं भाजमित्यते पुरुषं संयम वक्रतुण्ड महाकाय कोटि सूर्य समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्ये सदा श्रीमन्महागणाधिपतये नमः। हे बेटा हे हमारे आदत स्कूल वाली है करियर बोले वाली बाएं हाथ बाएं हाथ में देखा हम बोला मंत्र एक गौरी गणेश गौर पे दूध लाना अक्षर छोड़ा देखा ये अक्षर है ना इसे ओम श्रीमन महागणाधिपतये नमः। श्रीमन महागणाधिपतये नमः। लक्ष्मी नारायणाभ्यां नमः। उमा महेश्वराभ्यां नमः। वाणीरंगभाभ्यां नमः। सती पुरंदराभ्यां नमः। मातृचंगम्भ्यो नमः। स्थान देवताभ्यो नमः। कुल देवताभ्यो नमः। राम देवताभ्यो नमः। वास देवताभ्यो नमः। क्षेत्र देवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। तू ना दे पाती है हमें कहती है कुर्सी दे दो यार। वाह भाई यार भाई ले ले जाओ। भैया बोल रहा है गाँ है लावे गाँ है लावे गाँ है वो गया यार सतीश गाँ मालिक संकल्प अरे ये दक्षिणा ना है पैसा ना है। ओम बोल भैया चल चल भैया एक साथे बोले पड़ी। ओम ओम हरि ओम हरि ओम हरि ओम विष्णु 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 श्रीमद् भागवते महापुरुष विष्णु विद्या प्रादेशे से 12 कल्पे जम्बूद्वीपे भारतवर्षे भरतखंडे आरभ्य देशांतर्गते सुल्तानपुर जनपदे पूरे बेनीमाधव ग्रामे पिंगल नामक समुद्रे दक्षिणे मासानां मासोत्तमे शुभ मासे मार्गशीर्ष मासे कृष्णपक्षे द्वितीयां तिथौ रोहिणी नक्षत्रे सुयोगे अमुक अमुक रास्ते शुभ शुभ योगे अमुक कश्यप गोत्रोत्पन्न बेटा संजय संजय कुमार शर्मा कश्यप गोत्रोत्पन्न इनका नाम उमेश शर्मा हम स्वफलदान समय संजय कुमार स्वफलदान समय पृथ्वी गौर गणेश कलशाधिष्ठा देवता नौकरा देवता पूजनम अर्चनम हवनम अहम च करिष्ये। ओम अब आपका बोले दे बेटा आपका नाम बोल बताओ ना। उमेश कुमार सर्वनाम पृथ्वी स्वभगन्या फलदान समय पृथ्वी गौर गणेश नौकरा कलशाधिष्ठा देवता पूजनम अर्चनम हवनम अहम च करिष्ये। बोल जा ओम नमो अस्तु ओम ओम सहस्रमूर्ते सहस्रपादाशिश्रोर्वावे सहस्रनाम्ने पुरुषा सात कोटि युगदाणे नमः। ओम विष्णुवे नमः। ओम विष्णुवे नमः। ओम विष्णुवे नमः। फुलवा दे दिया ला बेटा जल्दी फुलवा बना। गणाधिसेवित। सेवितं कम पड़े दादा उल्ले है। उमासुतं शोकविनाशिकारिकं नमामि विघ्नेश्वर पादपङ्कजं। नमो देव्यै महादेव्यै शिवाय सत्यं नमः। नमः प्रकृते भद्राण्येता प्रसाद ध्यानार्थे पुष्पं समर्पयामि श्री गणेशाम्बिकां नमः। मंदिरिया अरे छोड़ दे बेटा। देवा कहीं तू तोड़ा यहाँ हम लगाई हमारा मेहनत था। इनके घर में कहना गया, इनके घर इलाहाबाद। ओम गणानां हवामहे प्रियणान्ताप्रियपदिग्गं हवामहे निधीनान्तानिधिपदिग्गं हवामहे। अहं जानामि ओम हे महेश पुत्रो समस्त विघ्नोपनाशके मांगल पूजा प्रसन्न शुद्धबुद्धिसहिता श्रीमन् महागणाधिपते नमः। आवायाम स्थापयामि पूजां। ओम गणपतये नमः। ये सुपारी छोड़, ये सुपारी सुपारी नहीं बेटा, इधर से इधर सुपारी छोड़। हाँ हाथ उठा बेटा, हटा दियो क्या माता जी को ध्यान पे। ओम अम्बे अम्बे बालिके नामानत कपाली सुभाग्नि कपाली वासी माता तनया देवी वरदाम संकल्प्यम लंबोदी चन्नी गौराभ्याम ओम भूर्भासा गौरी नमः। गौरी आवायाम मताभ्याम पूजाम ओम भूर्भासा गौरी नमः। ये गौरी ओम गौरी नमः। हाँ बेटा ये अक्षर देखा हम तो बोलो मन बोल दी ना एक पे गिरा। अच्छा ओम मनोजित जुता बेपतितानुज्ञ संबंधात विश्वदेवाय मानसस्ते ओम भूर्भासा श्री गणेश अपना सुप्रतिष्ठे वरदेवतां श्री गणेश अंबिकां नमः। हाँ बेटा दो दाना अक्षर गिरा के मुझे प्रणाम करिए। ले बेटा इन धरती से यही उठाओ उठाओ दो दाना अक्षर पृथ्वी गिरा के पृथ्वी प्रणाम करो। पृथ्वी गिरा के ओम पृथ्व्यै नमः भूम्यै नमः धात्रे नमः आधार शक्त्यै नमः। 3 बार जल गिरा बेटा। ओम पाद्यम तू ऐसे गिरा दे बेटा, तू ऐसे गिरा दिया 3 बार, तू ऐसे गिरा वही गिरा जाए। यही खरीगम गिरौत्या ना है खरीगम में गिरा। ओम पाद्यम अर्घम आचमनीयम स्नानियम कृपा ओम पृथ्व्यै नमः भूम्यै नमः धात्रे नमः आधार शक्त्यै नमः। हल्दी काट हमारे झरियावा ये लगा कुछ लगा बैठ जा। हाँ हल्दी लगा पृथ्वी। ओम दो लगा बेटा। ओम गंधद्वाराम दुराधर्षाम नित्यपुरुषाम करीश्री में सर्वभूतानां तैवेद्यं गंधं नित्यभ्यः ओम पृथ्व्यै नमः भूम्यै नमः धात्रे नमः आधार शक्त्यै नमः गंधं समर्पयामि अक्षत। ओम अक्षता से बेटा अक्षत ओम अक्षता से कुरुषे से कुमार स्वेत्याम समर्पयामि पृथ्व्यै नमः भूम्यै नमः धात्रे नमः आधार शक्त्यै नमः ओम माल्यकादीन सुगन्धेन मालादित्यात्मया पुष्पाणि परिदां पुष्पं समर्पयामि पृथ्व्यै नमः भूम्यै नमः धात्रे नमः आधार शक्त्यै नमः पुष्पाणि समर्पयामि। ओम चलिए हाथ में अक्षर ले बेटा कलसा। ओम त्वायामि ब्राह्मणते बद्मानु शास्त्रे यस्मानु अभिर्वै अभिर्मानु समान अभिर्पुरुषे स्थितस्य सुतां। ओम अपांगपते वरुणाय नमः। ओम ये कुर्सी रहा है निकाले के यार कभी कर दिया। ओम अपांगपते वरुणाय नमः। फालतू है निकाल बैठ के देखा गंदी है। तू चेक करा भाई तोरे ज्यादा कपड़ा यही बैठा तो ज्यादा था सफेद है मारता हूँ काला है ना जना है कहा जना है। सर्वे ओम भूर्भुवः ओम भूर्भुवः देवताभ्यो नमः। ओम अपांगपते वरुणाय नमः। 280 रुपये दे। हाँ फिर अच्छा कहा कितने का है? ऐसे गिरा। ओम भाई साहब 400 बताए नहीं हमरो यही मके 400 के मऊ दिखाए रहे चला और कपड़ा हम हुआ जाए चुटकुटियो मके चाहे जोन रात 300 रुपया दी 300 के ऊपर ना दी चला चाहे जोन पूछ लिया तुम 300 रुपया दवाओ चाहे जोन पूछ। ओम ब्रह्मा मुरारे त्रिपुरांतकारी भानु सदेभो सुतो बुधस्य गुरो सुक्रासनिराकेतवा सर्वे ग्रहा शांतिकरा भवन्तु। सूर्यात्मनि ओम ब्रह्मा मुरारे त्रिपुरांतकारी भानु सदेभो सुतो बुधस्य गुरो सुक्रासनिराकेतवा सर्वे ग्रहा शांतिकरा भवन्तु। सूर्याद् मंडलाद् नवग्रह देवताभ्यो नमः। आवायाम स्थापयाम पूजाम सूर्याद् मंडलाद् नवग्रह देवताभ्यो नमः। बाएं हाथ में रखो, बाएं हाथ में देखा इसे हम बोला सूर्य वही गिरा जो सूर्य। ओम ओम भूर्भासा सूर्याय नमः। सूर्य आवायाम स्थापयाम पूजा। ओम भूर्भासा चंद्र नमः। चंद्र से आवायाम स्थापयाम पूजा। अरे फिर एक काम ना एक काम कोरोना। ओम भूर्भाषा चंद्रसेन अवायाम स्थापयाम पूजन। ओम भूर्भाषा भौमाय नमः भौमाय अवायाम स्थापयाम पूजन। ओम भूर्भाषा बुधाय नमः बुधाय अवायाम स्थापयाम पूजन। ओम भूर्भाषा बृहस्पति नमः बृहस्पति अवायाम स्थापयाम पूजन। ओम भूर्भाषा शुक्राय नमः शुक्राय अवायाम स्थापयाम पूजन। ओम भूर्भाषा शनिश्चराय नमः शनिश्चराय अवायाम स्थापयाम पूजन। ओम भूर्भाषा राहु नमः राहु अवायाम स्थापयाम पूजन। ओम भूर्भाषा केतु नमः केतु अवायाम स्थापयाम पूजन। ओम ओम भूर्भाषा सूर्याद मंडलाद नौकरा देवता सुप्रत्यक्षे वर्धे भविता सूर्याद मंडलाद नौकरा देवता भ्यो नमः। देखा बेटा, ये पानी से ये गणेश है, ये गणेश है। ओम नारायण नमः। लगा लिया ओम माधवाय नमः माधवाय ओम माधवाय नमः माधवाय ओम श्रीकेशाय नमः ओम गोविंदाय नमः ओम गोविंदाय नमो नमः ओम गोविंदाय नमो नमः। ओम गंधद्वारां दुरादर्शां निपुष्टां ओम गंधद्वारां दुरादर्शां निपुष्टां ओम चित्रूपेण महामाया शिखा मध्ये तेजे विद्धि कुरुते। ओम भूर्भुवस्सुः एक उसे जहाँ बैठा है पानी गिरा पृथ्वी विनियोग पानी गिरा बेटा। ओम पृथ्वी, हाँ ओम पृथ्वी छोड़ दिया दिन भर ना करेगा। ओम पृथ्वी देवी पवित्रम कुरुचासनम ओम पूर्वो देवताभ्यो नमः। ओम पृथ्वी देवी पवित्रम कुरुचासनम। ओम क्या हुआ पिछली बार भी आया। ओम पवित्रस्तावस्तव्य फूल ना फूल पूछो, ए फूल ला दियो है सत्यम। ए भोंचड़ी वाले सुंदर। अरे पंडित जी फूल बहुत है। अरे एक फूल फूल इतना काम चले बोल भैया। और लाओ फूल। हाँ चलिए चलिए भगवान जी को ध्यान करिए। ओम नमो वस्तुवंताय सहस्रमूर्ते सहस्रपादाय चतुर्वाय सहस्रनाम्ने कोटि युगधारिणे नमः। नमो ब्रह्मा देवा गो ब्रह्म कृष्णाय गोविंदाय नमो नमः। गोविंदाय नमो नमः। ओम स्वस्तिना इंद्रो विद्धस्सो स्वस्तिना पूषा विष्णुवेद स्वस्तिनो अरिष्टनेमि स्वस्तिनो बृहस्पति ददातु। ओम शांति अंतरिक्षं शांति पृथिवी शांति आपा शांति ओषध्या शांति वनस्पति शांति। प्रदीप सितार के तार को इतना कसो को टूट जाए, सितार के तार को इतना ढीला करो को बजे ना। सिखवा बेटवा भैया नहीं नहीं हम उससे ना कहा थे बेटा। अरे तू कहा था लड़का जोर दबा देते योग था भाई अरे पंडित को ज्यादा ऐसा तो सजाओ भैया। वस्त्र फल अक्षत दूर्वा हल्दी चंदन आदि आदि वस्तुएं ओम उधर उधर देखो। नहीं दूसरे ने देखा, सबको देख लिया क्या रात के गड़बड़ रहा है, वो ठीक रहा है। नहीं हमें चिंता नहीं, हमारे तो महीनों में 2-4 जगह होती है। भैया देखिए कुछ काम ये कुछ पंडित जी को पानी छिड़का, हमारे ऊपर पानी छिड़का। ओम नमो ब्रह्मदेवा गो ब्रह्मचार्य जगत कृष्णा गोविंदाय नमो नमः। ओम नमो ब्रह्मदेवा गो ओम नमो ब्रह्मदेवा गो ब्रह्मचार्य जगत कृष्णा गोविंदाय नमो नमः। गोविंदाय नमो नमः। ओम गंगद्वाराम द्वादशामि ओम मरियो मरियो।